इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः रूपलाल शर्मा। आदौ मुख्य वार्ताः। संसदः वित्तीय व्यय विवरण सत्रे राष्ट्रपतिः स्वीय अभिभाषणे प्रोक्तवती यत् वर्तमान सर्वकारः स्थिरो निर्भीको निर्णायकश्चास्ति। आर्थिक सर्वेक्षण समाख्यानुसारम् अनुमानितं यत् आगामि वित्तीय वर्षे यथार्थतः अशेष गृहीय आर्थिक वृद्धिः सार्ध षड् प्रतिशतं भविष्यति। प्रधानमंत्री श्री नरेन्द्र मोदी अवदत् यत् विश्व समुदायस्य अपेक्षया भारतदेशीय वित्तीय स्थिति समुचिता वर्तते, अथ च विश्वमपि भारतस्य वित्तीय व्यय विवरण पत्रस्य प्रस्तुति कालं विशेषतया पश्यति। अन्ताराष्ट्रिय मुद्रा कोषाधिकारी प्रोक्तवान् यत् यद्यपि अखिलेपि विश्वे प्रतिकूल आर्थिक स्थितिः विद्यते, पुनरपि भारतं विश्वे सर्वाधिक वेगेन विकासशील राष्ट्ररूपेण प्रतिष्ठितम् अस्ति। अपि च नागालैंड मेघालय विधानसभा निर्वाचनार्थं नामांकन प्रविष्टि अधिसूचनया सहैव नामांकन प्रपूरणस्य प्रक्रिया अपि समारब्धा। अथ वार्ताः विस्तरेण। संसदः वित्तीय व्यय विवरण सत्रे राष्ट्रपतिः स्वीय अभिभाषणे प्रोक्तवती यत् वर्तमान सर्वकारः स्थिरो निर्भीको निर्णायकश्चास्ति। अनेन सहैव तया प्रोक्तं यत् अयं सर्वकारः विशिष्ट स्वप्नानपि साकारीकर्तुं कार्यं कुरुते। सर्वकारस्य निर्भीकतायाः ज्ञानम् एतस्मादेव भवति यत् तत्र सर्जिकल स्ट्राइक आतंकवादोन्मूलनाय च विशिष्ट कार्याकरणेन सहैव वास्तविक नियन्त्रण रेखायां कस्यापि दुःसाहसिक कृत्यस्य प्रतिकारः समुचिते काले क्रियते। अपि च अनुच्छेद 370 तीन तलाक सदृशाणां प्रकरणान्तर्गत जात समस्यानां निदानमपि अनेन सर्वकारेण कृतमस्ति। राष्ट्रपतिः व्यय विवरण सत्रस्य प्रथमे दिने संसदः द्वयोः सदनयोः संयुक्तोपवेशने भागं गृहीतवती। तत्र सा सेंट्रल हॉल मध्ये स्वीये संबोधन भाषणे अवदत् यत् आविश्वं भारतस्य प्रतिष्ठा सम्प्रति वर्धते, तथा च वयं पश्यामः यत् प्रथमवारं जनः सर्वकारस्य कार्यकाले सकारात्मक परिवर्तनं पश्यन्ति। सा अवदत् यत् पूर्वं भारतदेशः स्वीय समस्यानां समाधानाय अपरराष्ट्राणि प्रति पश्यति स्म, परन्तु अधुना स्वयमेव सर्वासां समस्यानां समाधानं सर्वकारेण क्रियते। अधुना तु अन्येषु राष्ट्रेषु जात समस्यानामपि समाधानम् अयं सर्वकारः करोति इति वैशिष्ट्यम् अधुना एतस्य सर्वकारस्य वर्तते। G20 अध्यक्षता विषये राष्ट्रपतिना प्रोक्तं यत् एक पृथिवी एक कुटुम्बः एक भविष्यम् इत्येतैः मन्त्रैः सह देशः G20 सदस्य देशानां सहयोगेन वर्तमान वैश्विक आह्वानानां सामूहिक समाधान अन्वेषणाय निरन्तरं प्रयासं करोति। आर्थिक सर्वेक्षण समाख्यानुसारं अनुमानितं यत् आगामि वित्तीय वर्षे वास्तविक रूपेण अशेष गृहे आर्थिक वृद्धिः सार्ध षड् प्रतिशतं भविष्यति। श्वः केन्द्रीय व्यय विवरण पत्रस्य प्रस्तुतिं वित्तमन्त्री निर्मला सीतारमणः करिष्यति। ततः पूर्वं अद्य संसदः द्वयोरेव सदनयोः सर्वेक्षण समाख्या इयं प्रस्तुता। तत्र भारतीय अर्थव्यवस्थायाः उपसप्त प्रतिशतं यावत् वर्तमान वित्तवर्षे स्थास्यतीति कथितम्। वित्तमन्त्रिणा इदमपि कथितं यत् आविश्वम् अस्माकम् आर्थिक वृद्धिः विश्वस्य पञ्चमी बृहदर्थव्यवस्थात्वेन सम्प्रति वर्तते। अस्मिन् मार्च मासं यावत् भारतस्य गृहे आर्थिक विकास प्रतिशतता प्रायः सार्ध 3 ट्रिलियन अमेरिकीय डॉलर इति भविष्यति। सर्वेक्षणे इदमपि अनुमानितं यत् उपभोक्तृ मूल्य वर्धनमपि अतीव न्यूनं जातमस्ति इति। प्रधानमंत्री श्री नरेन्द्र मोदी अवदत् यत् विश्व समुदायस्य अपेक्षया भारतदेशीय वित्तीय स्थितिः समुचिता वर्तते।
अतः विश्वमपि भारतस्य व्यय विवरण पत्रस्य प्रस्तुतिकालं विशेषतया पश्यति। संसदः व्यय विवरण सत्रात् प्राक् प्रधानमन्त्री अवदत् यत् भारतीय व्यय विवरण प्रस्तुतिः सामान्य नागरिकाणाम् आशाः आकांक्षाः च दृष्टौ निधाय प्रस्तूयते। तत्र सर्वकारस्य ध्येयवाक्यमेव भारतं प्रथमम् इति वर्तते, तदनुसारमेव सर्वकारेणापि कार्यं क्रियते। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। अन्ताराष्ट्रिय मुद्रा कोषः उक्तवान् यत् यद्यपि अखिलेऽपि विश्वे प्रतिकूल आर्थिक स्थितिः विद्यते, तदपि भारतं विश्वे सर्वाधिक वेगेन विकासशील राष्ट्ररूपेण प्रतिष्ठितमस्ति। अन्ताराष्ट्रिय मुद्रा कोषेण अद्य स्वीय वैश्विक आर्थिक परिदृश्य विवरणस्य जनवरी मासस्य समाख्या विषयिकी एषा सूचना प्रसारिता। अस्मिन् विवरणे कथितं यत् भारतं ऐषमः वर्षे 6.1 परिमितं विकास गतिं प्राप्स्यति, अथ अग्रिम वर्षे प्रबल स्थानिक अभियाचन कारणेन 6.8 परिमितं विकास गतिः प्राप्स्यते। कोषेण इदमपि सूचितं यत् एशिया महाद्वीपस्य नवोदितेषु विकासशीलेषु क्षेत्रेषु विकासगतिः अस्मिन् वर्षे 5.3 परिमितम् अथ च अग्रिमवर्षे 5.2 परिमितम् भविष्यति। मुद्राकोषेण निगदितं यत् आर्थिक अवमन्दतायाः चिन्तायामपि वैश्विक अशेष स्थानिक उत्पादनमपि प्रतिव्यक्ति वैश्विकम् अशेष उत्पादनम् ऋणात्मकम् न जातम्। नागालैंड मेघालय विधानसभा निर्वाचनार्थं नामांकन प्रविष्टि अधिसूचनया सहैव नामांकन प्रपूरणस्य प्रक्रियापि समारब्धा। प्रत्याशिनः फरवरी मासस्य 7 दिनांकं यावत् स्वीय नामांकन पत्राणि प्रवेशयितुं शक्नुवन्ति। नामांकन निरीक्षण प्रक्रिया फरवरी मासस्य 8 दिनांके भविष्यति, अपि च प्रत्याशिनः फरवरी मासस्य 10 दिनांकं यावत् स्वीय नामानि पुनः प्रतिस्वीकर्तुं शक्नुवन्ति। द्वयोरेव राज्ययोः मतदानं फरवरी मासस्य 27 दिनांके भविष्यति, मतगणना च तत्र मार्च मासे भविष्यति। अनेन सहैव त्रिपुरायां मतदानं फरवरी मासस्य 16 दिनांके भविष्यति। त्रिपुरा विधानसभा निर्वाचनाय नामांकन प्रवेशस्य प्रक्रिया श्वः समाप्तिं गमिष्यति। अवधेयं यत् निर्वाचन आयोगेन त्रिषु अपि राज्येषु स्वतन्त्र निष्पक्ष निर्वाचनार्थं व्यापक प्रबन्धाः विहिताः सन्ति। श्रीलंकायां पूर्वराष्ट्रपतिः मैत्रीपाला सिरिसेनाः प्रोक्तवान् यत् अग्रिम राष्ट्रपति निर्वाचने सः श्रीलंका फ्रीडम पार्टी इति दलस्य पक्षतः निर्वाचने भागं ग्रहीष्यति। तत्र राष्ट्रपतिः निर्वाचनं 24 तमाब्दे सितम्बर मासे च भविष्यति। कोलंबो मध्ये वार्ताहरैः स भाषमाणः पूर्वराष्ट्रपतिः ईस्टर संडे आक्रमण पीडित जनान् उद्दिश्य क्षमायाचनामपि कृतवान्। सः अवदत् यत् तस्य कार्यकाले इयं घटना सम्प्रवृत्ता आसीत्, यद्यपि सर्वोच्चन्यायालयेन इदम् अपि न कथितं यत् तेन कश्चित् अपराधः आचरितः, परन्तु कैश्चित् अधिकारिभिः सः उत्तरदायी अस्ति इति कथितम् आसीत्। राष्ट्रिय सुरक्षा परामर्शकः अजीत डोवालः उक्तवान् यत् विचारान् योजनाः च कार्येषु विशिष्ट लक्ष्येषु परिवर्तनाय समयबद्धानां केन्द्रित चरणानां महती आवश्यकता वर्तते। श्री डोवालः वैश्विक प्रौद्योगिकी मूल्य श्रृंखलायाम् एका विश्वसनीय आपूर्ति श्रृंखला सहायक योगदानकर्ता चेति रूपेण भारतस्य भूमिकायै बलं प्रदत्तवान्। राष्ट्रिय सुरक्षा परामर्शकः भारत अमेरिकयोः मध्ये प्रौद्योगिकी उपलब्धतां सहोत्पादनं सहविकासं च वर्धनाय निर्यात नियन्त्रणोपायानां महत्वमपि रेखांकितं कृतवान्। श्रीडोभाला भारत अमेरिका व्यापार संघस्य सम्मेलने भागग्रहणाय अमेरिकायां तत्र गतवान् अस्ति इति वार्ताः।